నల్గొండ జిల్లా అనుముల మండలం మారేపల్లి గ్రామంలో శ్రీ ఆంజనేయ స్వామి జయంతి వేడుకలు భక్తి శ్రద్ధల మధ్య అత్యంత వైభవంగా నిర్వహించారు. నవకలశ అభిషేకాలు, హనుమత్ హోమాలు, ఆకుపూజలతో ఆలయం ఆధ్యాత్మిక శోభను సంతరించుకుంది. భక్తుల హనుమాన్ నామస్మరణంతో మారేపల్లి గ్రామం మారుమోగింది. నల్గొండ జిల్లా అనుముల మండలం మారేపల్లి గ్రామంలో శ్రీ ఆంజనేయ స్వామి జయంతి వేడుకలు భక్తి శ్రద్ధల మధ్య అత్యంత వైభవంగా నిర్వహించారు. लक्ष्मी स्वाहा उपैतमां देव सखः कीर्ति शमननाथः प्रादुर्भूतोऽस्मिराष्ट्रेऽस्मिन् कीर्तिवर्धिं ददातु मे स्वाहा तद्विभासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमर्थञ्च सर्वान्यप्रदनैकहात् स्वाहा गन्धद्वारान्दुराधुर्चामितिपुष्टाङ्गरीशनीः ईश्वरीकं सर्वभूतानान्तामिह वक्वये श्रीं स्वाहा सत्काममाना यश्रुति प्रयतो भूत्वा जुहुयादाज्यमन्महं श्रियः पञ्चदशर्चञ्च श्रीकामस्तुतञ्जवे स्वाहा महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा आयं ओपुष्यरत्नमीशनन्माचनं पुनः विदरञ्च प्रयञ्च स्वाहा त्रिगुणसिद्धां विराजितवाक्प्रसङ्गाय श्रिये सत्यस्य महत्यः स्वाहा अस्य प्राणातपान् अत्यन्तश्चरविरोचना यक्षेन्महिषस्व स्वाहा इत्वा रुद्धं परमवान्निनावोक्तस्य ब्रह्मवर्चसप्रिजना श्रोत्रं च श्रवण स्वाहा देवी हिरण्यगर्भिणी देवी प्रसूवरी सुदने सत्यायने सीद स्वाहा पुत्रवती सावित्र्यानो देवी मह्किनी महोधरणे महोधरेश्वर स्वाहा शृंगे शृंगे जिज्ञे जिज्ञे विभीषणे स्वाहा विष्णुपत्नीं मही देवी माधवीं माधवप्रिया लक्ष्मीं बृहसीं देवी नमाम्यच्युतवल्लभां स्वाहा पुत्रवती सावित्रादिवच्चे वयस्पतिरं जराजानवस्तु स्वाहा शिवाजितां विष्णुपत्न्यो राष्ट्रीयशा नाथा सोजा मनोदाः अस्मद्मातरिष्ठो आदिसंधुवानावादा अभिनव ग्रन्थ स्वाहा विष्णुं भौतिकभरणं पृथिव्या अस्येषा नागिरतो विष्णुपत्नी स्वाहा विश्वज्ञचारिषयन्ति सुभोजि शिवानो अस्मदिरुपस्थे स्वाहा विष्णुपत्नी कृपया हनुमच्चेन्द्र सन्दर्भेन नवकलशनस्नवन महोत्सवाङ्गत्वेन मन्यसूक्त होमं मन्यरिन्द्रो मन्यदेवासुदेवो मन्यरोदावरुणो जातवेदाः मन्यं विषयेदेमानुशीर्याः पाहिनो उत्तरप्रदायकाय नमः मम शोकावति चित्रे नमः ओं सर्ववायु भञ्जनाय नमः ओं सर्वविद्धविमोक्षे नमः ओं रक्षोद्विध्वंसकारकाय नमः ओं परविद्यापरीजकाय नमः ओं परश्रवणविनाशकाय नमः ओं परयन्त्रणिकर्त्रे नमः ओं परयन्त्रप्रभायकाय नमः ओं सर्वग्रहविनाशिने नमः ओं भीमसेनसहायकृतये नमः ओं सर्वदुःखहराय नमः ओं सर्वलोकचारिणे नमः ओं मनोजवाय नमः ओं पारिजाता ध्रुवमूलस्थाय नमः ओं सर्वयन्त्रस्वरूपलये नमः ओं सर्वतन्त्रस्वरूपिणे नमः ओं सर्वयन्त्रात्मकाय नमः ओं महेश्वराय नमः ओं महाकायाय नमः ओं सर्वलोकहराय नमः ओं प्रभवे नमः ओं बलसिद्धिकारकाय नमः ओं सर्वविद्यासम्पत्प्रदायकाय नमः ओं कपिसेनकाय नमः ओं भविष्येतुराजनाय नमः ओं कुमारब्रह्मचारिणे नमः ओं रक्तकुण्डलदीप्तवदने नमः ओं सञ्चलद्वालसन्निग्धलम्बाधिघोज्ज्वलाय नमः ओं गन्धर्वविद्यारुत्पन्नाय नमः ओं महाबलाक्रमाय नमः ओं काराग्निवमोक्त्रे नमः ओं शृङ्खलाबन्धविमोचकाय नमः ओं सागरोक्तरक्तकाय नमः ओं प्रज्ञाय नमः ओं रामदूताय नमः ओं प्रतापतये नमः सरस्वती देव
विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् स्वाहा ओम आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् स्वाहा ओम आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् स्वाहा ओम आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् स्वाहा ओम आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् स्वाहा ओम आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् स्वाहा तन्नो हनुमत् प्रचोदयात् स्वाहा ओम आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् स्वाहा ओम आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् स्वाहा तन्नो हनुमत् प्रचोदयात् स्वाहा ओम आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्